ओम स्फटिकरजतवर्णं मौक्तिकीमक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे ददतमुरुगकक्षं चन्द्रचूडं त्रिनेत्रं विधृतविविधभूषं लक्षणामूर्तिमीडे विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतं पश्यन् आत्मनि मायया बहिर्वोद्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम् तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। नारायणः परो व्यक्ता दण्डमव्यक्तसम्भवम् अण्डस्यान्तस्तु मे लोकाः सप्तद्वीपा च मेदिनी। किञ्चित् उपायाः चत्वारः उपायाः लक्ष्मीतन्त्रं वर्तते। दिवाकरमहाभाग लक्ष्मीतन्त्रं वर्तते स्वामीचरण। तत्र उपायानां साङ्ख्य योग उपायानाम् आसीत् चतुर्भिः लक्षणैर्युक्तं त्रिविधं कर्म वैदिकं तदनन्तरं उपायानां वर्णनम् आसीत् कर्मणां विहितानां कर्मणाम् अनुष्ठानम् आश्रमादि कर्मणाम् अनुष्ठानं तदनन्तरं निषिद्धस्य परित्यागः तदनन्तरं काम्यस्य परित्यागः निषिद्धस्य परित्यागः सर्वान्ते कर्मणां सर्वकर्मसन्न्यासपूर्वकं ज्ञाननिष्ठया अवस्थानम्। जी उपायप्रकरणः तत्र एकैकं नियमो नाम तद्वृत्ति क्वचित् स्वापनलक्षणं न तदस्ति पृथिव्यां वा तत्र भागवतस्य श्लोकः आसीत् न तदस्ति पृथिव्यां वा दिवि देवेषु वापनः पुनः तत्त्वं प्रकृतिजैर्मुक्तैर्यत् यदेभिः स्यात् त्रिभिर्गुणैः। जी सुख दुःख तथा मोह विषयस्थाश्च कुर्वते शरीरेन्द्रियता याता गुणा कर्माणि कुर्वते इति तस्य मते नित्यं या गुणात्ययम् अश्नुते। अत्र गीतासु यत् अस्य लक्षणानि प्रोक्तानि उदासीन त्रिगुणातीतस्य तासामेव लक्षणानां तेषामेव लक्षणानाम् अत्र पुनः विवर्तते। षोडशे अध्याये श्री कथयति व्याख्यानं महतः शक्र शृणुष्वावहितो मम वैषम्यस्य समुन्मेषो गुणानां प्रथमो हि सः समहन् नाम तस्यापि विधास्त्रिस्र प्रकीर्तितः सात्विको बुद्धिरित्युक्तो राजस प्राण एव तामसः काल व्याख्या मीमांसा। ये भगवत्या ये स्वतः षोडशे अध्याये महतः व्याख्यानं शृणु यत् महत अव्यक्त महत त्रिविध अहंकार इत्यादीनां सात्विक वैकारिक वैकृतिक राजस्य इति अहंकाराणां वर्णनं पुरा आगतः तस्य इदानीं विस्तरः उपदिश्यते ज्ञाप्यते भगवत्या महालक्ष्म्या। व्याख्यानं महतः शक्र शृणुष्वा वहितो मम वैषम्यस्य समुन्मेषो गुणानां प्रथमो हि यः
गुणानाम् अत्र क्षोभात् पूर्वं गुणानां साम्यावस्था भवति। साम्यावस्था तदनन्तरं तस्मिन् क्षोभः उत्पद्यते वैषम्यं भवति, गुणानां वैषम्यं भवति। वैषम्यं नाम कदाचित् सतोगुणस्य उद्रेकः, कदाचित् तमोगुणस्य उद्रेकः, कदाचित् रजोगुणस्य उद्रेकः। तो तस्य समन्वेषः प्रथमः यः गुणानां समन्वेषः भवति तस्य नाम महत्तत्वम्। जी। यावत् येषां साम्यावस्थायां स्थितिर्भवति गुणानां तावत् अव्यक्तम्। यदानीं किञ्चित् समन्वेषः भवति तस्य नाम महत्तत्वं भवति। महत् नाम तस्यापि विधास्त्रिस्र प्रकीर्तितः। समहत्तत्वं त्रिविधा भवति। महत् नाम समष्टिबुद्धिः। यथा प्रत्येकं चैत्रस्य मैत्रस्य सर्वेषां प्रातिस्विकं प्रतिव्यक्तिः एकैका बुद्धिर्भवति। सर्वेषां समष्टिबुद्ध्यात्मिकं भवति महत्तत्वं। तथा व्यष्टि प्रसंगे बुद्धयः भवन्ति सात्विकी, राजसी, तामसी। तद्वत् महत्तत्वेपि समष्टिबुद्ध्यात्मके महत्तत्वेपि त्रिविधा बुद्धिर्भवति। सात्विको बुद्धिरित्युक्ता राजसप्राणयेव हि, तामसकाल इत्युक्तस्तेषां व्याख्याम् इमां शृणु। महत्तत्वं गुणत्रयस्य संयोगेन बुद्धिः प्राणः काल इति त्रिधा विद्यते। महत्तत्वम् बुद्धिरध्यवसायश्च प्राणप्रयतनस्य च। बुद्धिर्निश्चयात्मिका, अध्यवसायः निश्चयः भवति। प्राणः प्रयतनस्य च, प्रयत्नचेष्टा इत्यादि प्राणस्य धर्मः। कालः कलनरूपस्य परिणामस्य कारणं। कालः भवति कलनरूपस्य परिणामः, वस्तूनां परिणाम हेतुः, पदार्थानां परिणाम हेतुः कालः। एवं महतोऽपि विकुर्वाणाद् अहङ्कारो व्यजायत। महत्तत्वेऽपि यदानीं विकृतिः समायाति तदानीम् अहङ्कारः उत्पद्यते। तथापि त्रिविधो ज्ञेयो गुणवैषम्य सम्भवात्। अहङ्कारस्य सत्त्व रज तम इति भेदेन त्रिप्रकारः। तामसाद् व्यदादिस्तु तन्मात्रगणोज्ज्वलः। तामसाद् अहङ्कारात् आकाश, वायुः, अग्निः, तेजः, जल, आपः और पृथ्वी इति एतेषां पंचमहाभूतानाम् उत्पत्तिर्भवति। जातः सत्त्वसमुद्रिक्तात् बुद्धीन्द्रियगणो महान्, कर्मेन्द्रियगणश्चापि राजसादुपयात्मकम्। तो सात्विकात् इदानीं सतोगुणस्य बुद्धीन्द्रियगणानां मनोबुद्धिचित्त अहङ्कार, या यद्वा बुद्धीन्द्रियगणानां श्रोत्रत्वक्चक्षुजिह्वा रसना घ्राण इत्यादीनाम् उद्भवः भवति, उद्रेकः भवति। और राजसाद भवति कर्मेन्द्रियाणाम् उद्रेकः। वाक्पाणिपादवस्त्रपायुः एतेषां पञ्चानां रजोगुणात् रजोगुणस्य उद्रेकात् सम्भवः उत्पत्तिर्भवति। उभयस्मात् समुद्भूतम् इतीयं सत्त्वपद्धतिः। अत्र प्रकृतिरेकैव मूलभूता सनातनी। उभयस्मात् सतोगुणात् रजोगुणाश्च इयं तत्त्वपद्धतिः समुद्भूतम्। तो अत्र प्रकृतिरेकैव। तत्र प्रकृतिः बहुविधा न भवति। प्रकृतिः न परिणमति। सा एका एव मूलप्रकृतिः सनातनी, एका एव तिष्ठति। महदाद्यास्तु सप्तान्ये कार्यकारणरूपिणः, तन्मात्रेभ्यः समुद्भूता विशेषा वियदाययः। इस महदादि सप्त अन्ये कार्यकारणरूपिणः यद्भवति तन्मात्रेभ्यः समुद्भूता विशेषा। ते विशेषाः तन्मात्रेभ्यो उत्पद्यन्ते। शब्दस्पर्शरूपरसगन्ध तेभ्यः वियदादयः पृथ्वी तेजो वायु आकाशाः। कर्मेन्द्रियगणौ पंचकौ मन एव च विकारा एव विज्ञेया एते षोडश चिन्तकैः। एतेषां षोडशानां ये चिन्तां कुर्वन्ति तेभ्यः तो वैकृतिक बुद्धि, कर्मेन्द्रियः और पंचकः, पंच इत्यर्थः, और मन एव, ये सर्वे षोडश चिन्तकाः एनं
विकाराः इत्येव मन्यन्ते। जी। चतुर्विंशत्येतानि तत्त्वानि कथितानि ते यावान् यश्चात्र वक्तव्यो विशेषो यादृशस्त्विह सर्वं कथितः पूर्वं तत्र तव वृत्र निषूदन। चतुर्विंशति तत्त्वानाम् अस्माकं श्रीविद्याक्रमे दिवाकर महाभागा जी जी स्वामीजी। सप्तविंशति नक्षत्राणि सन्ति। जी। तो आदिता गण्यतां कृत्वा किं भवति? अश्विनी भरणी अश्विनी कृत्तिका। भरणी कृतिका रोहिणी मृक्षिरा आर्द्रा अच्छा, पुनर्वसु पुष्या अश्विनी आश्लेषा भरणी मघा। कृत्तिका रोहिणी जी जी। अघो आश्लेषा पंचम नहीं नहीं, कृतिका रोहिणी मृक्षिरा मृगशिरा। तो जी मृगशिरा पर्यन्तं भवति पृथिवी अप तेज वायु आकाशः। जी जी। मृगशिरायानन्तरं आर्द्रा आर्द्रा पुनर्वसु पुष्य आश्लेषा मघा। आर्द्रा वसु आर्द्रा पुष्य आर्द्रा आर्द्रा पुनर्वसु पुनर्वसु पुष्य श्लेषा आश्लेषा श्लेषा मघा मघा मघा। मघा जी। पंचमी फाल्गुनी हाँ। न मघा मघा पर्यन्तं पंचमं पंचम नक्षत्रम्। भवन्ति शब्दस्पर्शरूपरसगन्धाः। अच्छा, शब्दस्पर्श रूपरसगन्धाः। रसगन्धः। जी जी। मघायानन्तरं पूर्व फाल्गुनी उत्तर फाल्गुनी हस्त चित्रा स्वाति। विशाखा। स्वाति ही पंचमः। पंचम स्वातिः। जी एतानि भवन्ति वाक्पाणिपादोपस्थपायवः जी। स्वातिपर्यन्तं। तदनन्तरं विशाखा पर्यन्तं हुआ। अ, स्वाति, अच्छा स्वाति पर्यन्तं, ठीक। स्वातिपर्यन्तं। विशाखा अनुराधा ज्येष्ठा मूल पूर्वाषाढ़। पूर्वाषाढा भवन्ति श्रोत्रत्वक्चक्षुजिह्वा रसना घ्राणः। जी। तदनन्तरं पूर्वाषाढा उत्तराषाढा। उत्तराषाढ़ श्रवण धनिष्ठा शतविखा शतभिषा पूर्व भाद्रपद। पूर्वभाद्रपद। ये पञ्चाः भवन्ति मनबुद्धिचित्त अहङ्कारः। मनबुद्धिचित्त प्रकृतिपुरुषः अहङ्कारः। ये अहङ्कार मनोबुद्धिचित्त। तदनन्तरं जी। श्रवण धनिष्ठा शतविखा पूर्व। उत्तरा भाद्रपद रेवती। उत्तरभाद्रपदः भवति जीवात्मा। न ये सम्यक् अस्य संगतिः न लभ्यते। एकवारं पुनः पठ्यताम्। अश्विनी भरणी कृत्तिका भरणी कृतिका रोहिणी मृगशिरा। मृगशिरा पर्यन्तं पञ्चमहाभूतानि। जी। तदनन्तरं आर्द्रा पुनर्वसु पुष्य आश्लेषा मघा पंचतन्मात्राणि। पंचतत्व हो गए ये, पंच महाभूत। और ये हो गया पंच महाभूतादनन्तरं पंचतन्मात्राणि। तदनन्तरं पूर्व फाल्गुनी उत्तर फाल्गुनी हस्त चित्रा स्वाति। स्वातिपर्यन्तं कर्मेन्द्रियाणि। तदनन्तरं स्वातिः पूर्वाषाढा उत्तराषाढा ज्येष्ठा। पूर्वाषाढा उत्तराषाढा सम्यक् न श्रूयते। श्रवण धनिष्ठा पूर्वाषाढा उत्तराषाढा एतत् पूर्वं स्वपर्यन्तं। तदनन्तरं विशाखा
ज्येष्ठा मूल पूर्वाषाढ़ पूर्वाषाढ़ पर्यंतम एतानि पंच नक्षत्राणि मनोबुद्धि चित्त अहंकार अंतःकरण चतुष्टयम् बुद्धि तदनन्तरं चित्त मूल अहंकार। तो ज्येष्ठा मूल अत्र नक्षत्राणाम संख्या पंच। ये एतावता उसके बाद आएगा उत्तराषाढ़ चतुर्विंशति जाता चतुर्विंशति जी चतुर्विंशति नक्षत्र तदनन्तरं ज्येष्ठा मूल ज्येष्ठा ये मूल एतत् पर्यन्तम अत्र हम नहीं पूर्वाषाढ़ उत्तराषाढ़ श्रवण धनिष्ठा शतभिषा शतभिषा पर्यंतम जी प्रकृति पुरुषः न प्रकृति पुरुषः जीवात्मा परमात्मा जी सप्तविंशति नक्षत्राणि सन्ति सप्तविंशति नक्षत्राणि सन्ति जी सप्तविंशति नक्षत्राणि सन्ति चतुर्विंशति तत्त्वानि सन्ति तो चतुर्विंशति तत्त्वेषु तत्र चतुर्विंशति तत्त्वं पञ्चविंशतितमः पुरुषः भवति षड्विंशः जीवात्मा सप्तविंशः परमात्मा सप्तविंशः परमात्मा जी अस्य विस्तरः वरिवस्या रहस्ये नक्षत्राणां ये न्यासे षोडशन्यासे नक्षत्रन्यासे अस्य रहस्य प्रोक्तं नित्या षोडशी कारणवे अन्यत्रापि श्रीविद्यारत्नाकरेऽपि पृथक्तया उक्तं वर्तते सप्तविंशति नक्षत्रेषु चतुर्विंशति तत्त्वानि पञ्चविंशतितमः पुरुषः षड्विंशतितमः षड्विंशतितमः भवति जीवः और सप्तविंशतितमः परमात्मा जीवः परमात्मा एवं सप्तविंशति नक्षत्राणां चतुर्विंशतिरेतानि तत्त्वानि कथितानि ते यावान् यश्चात्र वक्तव्यो विशेषो यादृशस्तिः ससर्वः कथितः पूर्वं तव वृत्र निषूदन विंशत्या च त्रिभिश्चैव वैकारैः स्वैः समन्विताः। तो एतावता वैकारिकं सर्ग महत्तत्वस्य त्रिविधं महत्तत्वं तदनन्तरं महत्तत्वे किमासीत् अहंकारस्य उत्पत्ति तत्र राजसेन प्राणाः तन्मात्राणि प्राणाः और अग्रे कर्मेन्द्रियाणि पंचमहाभूतानि अहंकारः अहंकारस्य त्रैविध्यम् अहंकारात् पंचतन्मात्राणि ज्ञानेन्द्रियाणि पंचमहाभूतानि एवं चतुर्विंशति तत्त्वात् पुरा यत् प्रोक्तं योगैः सांख्य आदौ वेदान्तेन तदनन्तरं योगेन तदनन्तरं सांख्येन अस्य क्रमशः एतावता सांख्ययोगेन भगवत्प्राप्तिः कथं भवति इति स्थापितम्। इयं प्रकृतिरव्यक्ता कथिता ते सुराधिप व्यक्ता व्यक्तमयी सैषा नित्यप्रसवधर्मिणी नित्य सर्वं सृष्टिजातं ब्रह्माण्डजातं प्रसवति विलक्षणा सा विज्ञेया चित्शक्तिरविनश्वरा सजीव कथित सद्भिस्तत्त्वशास्त्र विशारदैः। सा प्रकृतिः विलक्षणा चित्शक्तिः अविनश्वरा जीव इति कथितः। मूल प्रकृतिरेव जीवः। अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो ये इदं धार्यते जगत्। एतावता यत् प्रोक्तं पृथिवी भूमिरापो नलो वायु गीतासु उक्तं भगवता भूमिरापो नलो वायु खं मनो बुद्धिरेव च अहंकारितीयं भिन्ना प्रकृतिरष्टधा। अपरेयम् इतस्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूतां
अत्रापि विलक्षणा सा विज्ञेया अपरे जीवभूता महाबाहो ये इदं धार्यते जगत् विलक्षणा सा विज्ञेया चित्शक्तिरविनश्वरा स जीव कथिता सद्भिः तत्वशास्त्र विशारदैः जी अयं स्वरसतः शुद्धः केनापि शोधनादि नैरपेक्षेणैव शुद्धः स्वभावतः शुद्धः परिणाम विवर्जिता परिणामित्वम् अस्यापि जीवस्य अत्र ये अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे परामि अपराया प्रकृतिः वर्तते परा प्रकृतिः जीवरूपा तो जीवः स्वरसत एव शुद्धः तस्मिन् परिणामित्वं नास्ति कूटस्थः चिद्घनः नित्यः अनन्तः और अप्रति संक्रमः तस्य प्रतिसंक्रमः जीवस्य विलयादिकं जीवस्य न भवति अप्रतिसंक्रमः इमौ स्वरसतो सक्तौ सक्तात्मानौ विवस्थितौ प्रकृतिपुरुषश्चैव महद्भ्यश्च महत्तरौ लिंगं ग्राह्या उभौ नित्याौ अलिंगौ चाप्युभावपि साधर्म्यमेव एवमावेद्यम् अनयोर अग्रे अनयोर शक्र कथ्यमानं निबोध में न साधर्म्यमेव अनयोरुन्नयेत् बुधः उन्नयेत् बुधः उभयोरुन्नयेत् बुधः लिंगग्राह्यो उभौ नाम प्रकृतिः पुरुषश्च लिंगग्राह्याः स्वतः तत्र लक्षणाद अनुमानेन तत्र अनुमानस्य सामग्री न भवति प्रकृतिपुरुष इत्यादिना अलिंगौ च उभौ अपि केवलम् अनुमानेनैवस्य लक्षणैः अनुमीयते नित्याौ अलिंगौ च उभौ अपि साधर्म्यमेव एवम् आद्येवम् अनयोरुन्नयेत् बुधः येषां साधर्म्यमेव तावत् चिन्तनीयम् वैधर्म्यम् अनयो शक्र कथ्यमान निबोध में एवम् अनयोः साधर्म्यम् उन्नयेत् जानीयात् यत्र कश्चित् मुद्रण त्रुटिः वर्तते वैधर्म्यम् अनयो शक्र कथ्यमान निबोध में प्रकृति त्रिगुणा नित्य सततं परिणामिनी एतावता साधर्म्यं प्रोक्तम् इदानीं वैधर्म्यं किं प्रकृतिस्त्रिगुणा नित्य सततं परिणामिनी अविवेकाप्यशुद्धा च सर्वजीव समासदा विषयो चेतना चैव दुःख सुख विमोहिनी मध्यस्थ पुरुषो नित्य क्रियावान अप्यविफल साक्षी दृश्य तथा दृष्टा शुद्धोनंतो गुणात्मक अत्र उपनिषद और सांख्यानां मतम आदाय उभयोः समन्वयः कृतः असंगो ययं पुरुषः अविवेका अप्यशुद्धा च सर्वजीव समासदा सा प्रकृतिः त्रिगुणा सर्वेषु जीवेषु समत्वेन वर्तमानाः विषयः अर्थात प्रमेयः अचेतना चैत्यरूपिणी सुख दुख विमोहिनी सुख दुखादिभिः सा प्रकृतिः पुरुषं व्यामोहयति मध्यस्थ पुरुषो नित्य मध्यस्थ अत्र मन्ये कूटस्थ इत्यस्य अर्थे प्रयुक्तम् अस्ति मध्यस्थः भवति असंगः असंगो ह्ययं पुरुषः मध्यस्थ पुरुषो नित्य क्रियावानप्यविह्वलः पुरुषे कर्तृत्वे सत्यपि पुरुषे विकारित्वं न भवति अर्थात स केवलं सन्निधि मात्रेणैव प्रकृतिं स्फूर्जयति क्रियावानप्यविह्वलः साक्षी दृशिस्तया दृष्टा शुद्धोऽनन्तो गुणात्मक प्रकृति पुरुष विवेके पुरुषः साक्षी दृष्टा दृशिः साक्षी दृशिः तथा दृष्टा दृशि अपि वर्तते दृष्टा अपि वर्तते दृशिः नाम कश्चित् दर्शनक्रियायाः रामसलाई महाभाग साक्षी दृशिस्तथा दृष्टा शुद्धोऽनन्तो गुणात्मकः साक्षी दृशिः ज्ञाता चेता शुद्धः केवलो निर्गुणश्च इत्यादि अन्यत्रापि शास्त्रेषु लिखितं शुद्धोऽनन्तो गुणात्मक वैधर्म्यम् अनयोरेतत् प्रकृतिं चानयो शृणु
साधर्म्यं प्रोक्तम् इदानीं वैधर्म्यम् उच्यते। पठ्यतां भगवान्। वैधर्म्यमनयोरेतत् प्रकृतिं चानयो शृणु यासा सदा सदाख्यादि विकल्प विकला ध्रुवा नित्योदिता सदानंदा पूर्ण षाड्गुण्य विग्रहा अहम नारायणी शक्तिर्विष्णुः श्रीरनपायिनी मत्तः प्रभवतो हेतौ मय्येव लयमेष्यतः साहमेतावती भावैर्विविधैर्विस्तृतिः विस्तृतिं गता। साहम् एतादृशैर्भावै विविधां विस्तृतिं गता। जी जी। तो वैधर्म्यं प्रोक्तं साधर्म्यं प्रोक्तं आदौ साधर्म्यं प्रोक्तं तदानीं वैधर्म्यं प्रोक्तं प्रकृतिपुरुषयोः। जी। नित्योदिता को वर्तते। अच्छा, मत्त प्रभव नित्योदिता सदानंदा पूर्ण षाड्गुण्य विग्रह। अत्र इहापि षाड्गुण्य ऐश्वर्य बल विक्रय बल वीर्य इत्यादि षड्गुणानां विपेक्षया षाड्गुण्यम्। पूर्ण षाड्गुण्य विग्रह अहं नारायणी शक्तिर्विष्णोः श्रीरनपायिनी। मत्त प्रभवतो ये तो ये अत्र ये प्रकृति ही ये तस्मात् अपि विभिन्ना तस्मात् भिन्ना वर्तते। पुरा या प्रकृति ही इयं प्रकृतिरव्यक्ता कथिता ते सुराधिप ये अत्र या अव्यक्ता प्रकृति प्रोक्ता तस्मात् अपि परतरा नारायणी शक्तिः नित्योदिता सदानंदा पूर्णषाड्गुण्य विग्रह अहम नारायणी शक्तिर्विष्णोः श्रीर अनपायिनी। मत्त प्रभवतो ये तो मय्येव लयमेष्यत साहमेतावती भावैर्विविधैर्विस्तृतिं गता। मम विस्तारः कथं भवति? प्रकृतिं यान्ति भूतानि तत्र किं प्रोक्तं गीतासु? अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव। मत्त एव एतौ मत्त प्रभवतो ह्येतौ प्रकृतिपुरुषौ मत्त एव येषां प्रभवः मय्येव येषां लयः भवति साहम् एतावती भावे विविधैर्विस्तृतिं गताः। येषाम् अनया प्रकृतिपुरुषयोः द्वारेण मम विस्तरः जातम्। नारायणे प्रतिष्ठाय पुनस्तस्माद् नारायणे प्रतिष्ठाय पुनस्तस्माद् उदेम्यहम् एको नारायणो प्रोक्तम् अनपायिनी नाम कदानीमपि नारायणात् पार्थक्यं न भवति। अविनाभावभूता अविनाभावभूता प्रकृतिं तत्सर्वं यत् विस्तृतं यत् मम संकल्पेन प्रकृतिपुरुषात्मकं जगत् सर्वं नारायणे अहं प्रतिष्ठापयामि। पुनस्तस्मात् न प्रतिष्ठाय मम अहं नारायणे प्रतिष्ठिताः पुनः तस्मादेव अहम् तस्माद् उदेम्यहम्। ये आत्मनेपदं वर्तते। एको नारायणो विष्णुर्वासुदेवः सनातनः अपृथग्भूतशक्तित्वात् अद्वैत ब्रह्मनिष्कलं ज्ञानशक्तिबलैश्वर्य वीर्यतेजो महोदधिः निस्तरङ्गै सदैवासो जगदेतच्चराचरम् इति ते सांख्यविज्ञानं लेशतः शक्र दर्शितम्। एतावता ये प्राप्ति उपायेषु वैदिक कर्मानुष्ठानं नित्यानाम् और द्वितीयं सांख्य योगः और तृतीयः संन्यासः चतुर्थः संन्यासः। चतुर्षु उपायेषु द्वितीयं प्रोक्तं तत् सांख्यं। या तत्त्वगणना संख्या ता पुरा शीलयेत् बुधः। तत्र सांख्ये अस्माकम् उपदेशशास्त्रं वर्तते। यदि पुण्यपापादि प्रसंगादिकं भवति साक्षात् प्रपंचस्य बाधे कश्चित् न समर्थः तर्हि विद्वान् परिसंचक्षीत अर्थात प्रसंख्यानं कुर्यात्।
तत्प्रसंख्यानं कथं कुर्यात्? या तत्त्वगणना संख्या ता पुरा शीलयेत् बुधः। तत्त्वानां गणना चतुर्विंशति तत्त्वानां गणनां परिशीलयेत् जानीयात्। ततः साधर्म वैधर्म्यस्य रूप प्रभवादिकां चिन्तयेत्। कुर्यात् चर्चात्मिका संख्या शास्त्र तत्वोपदेशजाम्। शास्त्र तत्वेन तत्वस्य उपदेशेन या चर्चात्मिका संख्या भवति सिद्ध्यति तां कुर्यात्। चर्चायां हि संख्यायां सिद्धायाम अमलात्मनि उदेति या समीचीना संख्या सत्तत्वगोचरा एषा सा परमा संख्या मत्प्रसादात् समुद्भवा सांख्य दर्शनमे तत्ते परिसंख्यान वीरितम्। एव हि परिसंख्याय सांख्या मद्भावमागता। अनेन तत्त्वानां चिन्तनेन ज्ञानेन साधर्म वैधर्म्यादि चिन्तनेन तत्सर्वं या तत्त्वगोचरा या समीचीना संख्या उदेति परिसंख्यानेन, तो सा परमा संख्या मत्प्रसादात् समुद्भवता स्वयं बुद्धि प्रयोजनेन न भवति। कथं न भवति? यदि बुद्धिस्तु एकं तत्त्वमात्रं चतुर्विंशति तत्त्वेषु अंतर्भूता बुद्धिः। जी। केवलं बुद्ध्या एव सर्वेषां तत्त्वानां ज्ञानं न भवति। बुद्ध्यातीतः यः सांख्येषु अपि प्रकारान्तरे बुद्ध्यातीतं बुद्ध्यादिभ्यः अतीतः आत्मतत्त्वं मन्यते। एषा सा परमा संख्या मत्प्रसादात् समुद्भवा। तत्र भगवत्याः महालक्ष्म्याः प्रसादेनैव संख्या ज्ञायते। तो भगवत्या प्रसादेन या संख्या समुदेति समुद्भवति सा सांख्य दर्शनम एतत् परिसंख्यानम् ईरितम्। तस्य नाम भवति परिसंख्यानम्। तो एतत्ते शक्राय भगवती महालक्ष्मी कथयति परिसंख्यानम् उक्तम्। एवं हि परिसंख्याय सांख्या मद्भावम् आगता। से किं फलं परिसंख्यायाः? सांख्यमतावलम्बिनः कापिलेयाः कापिलेय सांख्यशास्त्रम् अनुसरतारः ते सर्वे बहवः मद्भावम् आगताः। यत्र साक्षात् तत्त्वस्य प्रपञ्चस्य बाधे कश्चित् प्रतिबन्धः स्यात् तत्र विद्वान् परिसंचक्षित। तत्र सांख्यशास्त्रमतम् अवलम्ब्य तत्त्वाधिका तत्त्वमयी तत्त्वमर्थस्वरूपिणी एवं विधां भगवती महालक्ष्मीं आराध्य तस्याः प्रसादेन तस्य प्रसादात् सा संख्या उदयति। अर्थात आत्मनः तत्त्वातीत स्वभावम् आत्मनः जानाति, तेन सह मद्भावम् आगता। एवं सांख्य मतम् आश्रित्य अपि बहवः मद्भावं प्राप्ताः। स्पष्टम्? जी जी स्वामी जी। रामसलाई महाभाग जी स्वामी स्पष्टं। लक्ष्मी तंत्रम् अधीयते अस्माभिः। जी जी पाठ्यक्रमे केवलं 10 परिमितं वर्तते, किन्तु अत्र अस्माकं 16 चलति। उपायो यस्तृतीयस्ते वक्ष्यते योगसंज्ञकः। तृतीयः चतुर्विधे उपाये सांख्य परिसंख्यानं व्याख्यातम्। इदानीं योगः नाम तृतीयः उपायः ज्ञाप्यते। यमाद्यंग समुद्भूता समाधि संस्थिति परे ब्रह्मणि श्रीनिवासाख्ये युत्थान परिवर्जिता। किं नाम योगः? तत्र पतञ्जलाः योगश्चित्तवृत्ति निरोधः। योगः चित्तवृत्ति निरोधः। तदा दृष्टुः स्वरूपेव स्थानं वृत्तिसारूप्यमितरत्र तद् अत्र न स्वीकृतम्। यमाद्यंग समुद्भूता समाधि संस्थिते परे तत्ते ब्रह्मणि श्रीनिवासाख्ये परब्रह्मणि या समाधि समाधानं साक्षात् चित्तलया भवति। कीदृश चित्तलया? व्युत्थान परिवर्जितः। यथा पातंजलेषु भवति किं
तदा वृत्तिसारूप्यमिदम् इतरत्र अत्र वित्थानं न भवति। साक्षात्कारमयी सा ही सिद्धि सद्ब्रह्मवेदिनां ध्यात्रिधेय विभागस्था मत्प्रसादात् समुद्भवा। तो ईदृशः योगः अपि मत्प्रसादात् भगवत् अनुग्रहेणैव समुद्भवति। जी। इदानीं पातञ्जलानां योगात् और महालक्ष्मी तंत्रे प्रोक्तात् योगात् भेदः स्पष्टं जातम्। जी जी स्वामी। यमाद्यंग समुद्भूता यमः अहिंसा अस्तेय अपरिग्रह शौच संतोष तप स्वाध्याय ईश्वर प्रणिधानानि। यमादि नियमादि अंग संभूता तदनंतरम भवति आसन प्राणायाम प्रत्याहार धारणा ध्यान समाधि। अत्र समाधि नाम परतत्वे संस्थिति तत्र अवस्थान। परतत्वं किं? श्रीनिवासाख्य परब्रह्म। पुनः कीदृशी सा समाधि? व्युत्थान परिवर्जिता। तो सकृत अत्र व्युत्थान परिवर्जिता समाधि तर्ह्येव भविष्यति इदानीं भगवतः स्वात्मा भेदेन अभ्युपगमः स्यात्। यस्य प्रसादात् अहमेव विष्णुः इति मत्प्रसादात् समुद्भव। यस्य प्रसादात् अहमेव विष्णुः मय्येव सर्वं परिकल्पितं च इत्थं विजानाति। ईदृश प्रत्ययः भवति योगः महालक्ष्मी तंत्रे। जी। अत्र यमादि अंग संभूता यमः यत् तंत्रसारे और यद्वा तंत्रसार ग्रंथे यमानां वर्णनम् आसीत्। योगे तंत्रसार ग्रंथे तत्र षडंग योगः यम नियम वर्ज्यः यत् योगः आसीत् तस्यापि यत्र संगतिः शोभनं भवति। साक्षात्कारमयी सा ही सिद्धि सद्ब्रह्मवेदिनां ध्यात्रिधेय विभागस्था मत्प्रसादात् समुद्भवा। संयमो नाम सत्कर्म परमात्मैकगोचरः तत्पुनर्द्विधं प्रोक्तं शारीरं मानसं तु यत्। अत्र ध्यात्रिध्येय विभागस्था मत्प्रसादात् सा साक्षात्कारमयी। साक्षात्कार किं भवति इति द्वादशमे त्रयोदशमे तत् प्रोक्तं। साक्षात्कार किं नाम साक्षात्कारः? नहीं, साक्षात्कार अग्रे वक्ष्यति। अस्मिन् वर्तते साक्षात्कारः शिवार्कमणिदीपिकायां। संयमो नाम सत्कर्म। तत्र त्रयाणाम् एकत्र संयमः। प्रत्याहार धारणा ध्यान इत्यादि त्रिश्रेणाम् एकत्र संयमः। धारणा ध्यान तस्य समाधि येषां संयमः। अत्र संयमः परिभाष्यते। संयमो नाम सत्कर्म परमात्मैकगोचरं तत्पुनर्द्विविधं प्रोक्तं शारीरं मानसं तथा। ये सत्कर्म पुण्यम मानसम पुण्यम शारीरम पुण्यम तस्य नाम अत्र संयमः भवति। विस्तरेणाविधेयस्य इति समाधि संयमस्तथा विस्तरेणाविधेया अविधास्यते। समाधि और संयमः विस्तरेण येषाम् इदानीं विस्तरेण त्वामहं वक्ष्यामि इति भक्ति महालक्ष्मी कथयति। प्रथमो समुपायस्ते कर्मात्मा कथितः पुरा। तो कर्म अस्य संयमः और समाधिः अस्य कृते सर्वादौ किं करणीयं? कर्मात्मकः उपायः सर्वादौ कथ्यते। संज्ञानं जनयेत् शुद्धम् अंतःकरणशोधनात् तेन हि प्रीणिता साहं सदाचारं सेवनात्। सदाचारस्य सेवनेन और अंतःकरणस्य शोधनात् अंतःकरण शुद्धि द्वारा संज्ञानं जनयेत्। तेन संज्ञानं जनयति शुभेच्छा इत्यादिकम् उदयति। तेन अहं प्रीणिता तेन प्रसन्नाः अहं बुद्धियोगं ददामि बुद्धियोगं तम अंतःकरण शोधनम। तो अंतःकरण शोधनात् पूर्व श्लोके यत् अंतःकरण शोधनात् यत् संज्ञानं जनयति तत् बुद्धियोगं तदेव बुद्धियोगं।
अंतःकरण शोधनात् यत् संज्ञानं जनयति तस्य नाम बुद्धियोगः तं ददामि। सांख्यं नाम द्वितीयो यः उपायः कथितस्तव। तो बुद्धियोगः किं? सांख्ययोगे यत् पुरा अस्मिन् 15 अध्याये यस्य निरूपणं जातं तादृशं बुद्धियोगं ददामि। परोक्षशास्त्रजन्यौ निर्णयो दृढताङ्गतः प्रत्यक्षतां विवापन्नो मत्प्रीतिं जनयेत् परां तेन सांख्येन अहम् अतीव प्रीताः, मम प्रीतिकरः भवति सांख्ययोगेन यद् मम चिन्तनं भवति। अहं संख्यायमाना हि गुणवैभवैः उद्भावयामि तज्ज्ञानं प्रत्यक्षं यद् विवेकजं ज्ञानं भवति। तत्र ये सांख्यानामपि भवति, एक योगिनां विवेकख्यातिर्भवति। अष्टांग योगानुष्ठानेन अशुद्धिक्षये विवेकख्यातिः अविवेकख्याते धर्ममेघः विवेकख्यातिर्भवति योगिनां। सांख्यानां तत् विवेकजं प्रत्यक्षं भवति। विवेकजं प्रत्यक्षम् एकस्तु भवति केवलं बौद्धं ज्ञानं भवति, पुस्तकानि अधीत्य तत्त्वानां संख्यामात्रं ज्ञायते। अपरः भवति विवेकजं ज्ञानं। विवेकजं ज्ञानं कथम् उत्पद्यते? अस्यापि योगशास्त्रे उपायः क्षणस्य परिणामे संयमेन विवेकजन्यं ज्ञानम् उत्पद्यते। तत्र अहं संख्यायमाना हि स्वरूप गुणवैभवैः यदानीं मम परिसंख्यानं क्रियते तदानीं विवेकजं ज्ञानम् उद्भावयामि, अर्थात् प्रयच्छामि। ददामि बुद्धियोगं तं यद् भगवता प्रोक्तं तदैव अत्र तद्वद् इहापि प्रोक्तम्। तृतीयस्तु समाध्यात्मा प्रत्यक्षो विप्लवो दृढः प्रकृष्टतत्त्वसम्भूतः प्रसादातिशयो हि सः। आदौ विवेकजं ज्ञानं, तृतीयः समाध्यात्मं ज्ञानं। योगजं तत्र सर्वादौ सांख्ययोगेन अंतःकरणशोधनं किं भवति? शास्त्रजन्यं ज्ञानं। परोक्षः शास्त्रजन्यं, तदनन्तरं प्रत्यक्षः भवति, तदानीं भवति विवेकजं ज्ञानं द्वितीयं, तृतीयं समाध्यात्मम्। तृतीयस्तु समाध्यात्मा प्रत्यक्षो विप्लवो दृढः प्रकृष्टसत्त्वसम्भूतः प्रसादातिशयो हि सः। तृतीयः संख्यायां यद् ज्ञानं प्रत्यक्षं विवेकजन्यं ज्ञानं द्वितीयं भवति, तृतीयं भवति समाध्यात्मा ज्ञानं। समाध्यात्मा यत् प्रत्यक्षः दृढः अविप्लवः प्रकृष्टसत्त्वसम्भूतः सः प्रसादातिशयः। यत् मत्प्रसादात् यद् ज्ञायते तत्र मम अतिशयः प्रसादः यदानीं भवति तदानीं समाध्यात्मा प्रत्यक्षः भवति। यत् योगिनः यं ऋतंभरा तत्र प्रज्ञा ऋतंभरा प्रज्ञा भवति। श्रुत विषयान्या, दृष्टश्रुत विषयान्या, ऋतंभरा तत्र प्रज्ञा, सा ऋतंभरा प्रज्ञा समाधिजन्या भवति। तो ऋतंभरा प्रज्ञा भगवत्याः अतिशय प्रसादातिशयेन भवति। तृतीयस्य विधायोऽसौ संयमो नाम वर्णितः। अत्र संयमः यत् प्रोक्तं, तृतीयः संयमः भोगैः शुद्धैः अचाये। तृतीयस्तु तृतीयः संयमः, सः संयमो नाम वर्णितः भोगैः शुद्धैः त्रिधोद्भूतैः अत्यंत प्रीतये मम। संयमः तृतीयः यत् संयमः प्रोक्तं, ध्येय विभागः तृतीयः संयमः, तत् मे अतीव प्रीणाति। भोगैः शुद्धैः त्रिधोद्भूतैः, त्रिप्रकारैर्भोगैः यः शुद्धः तत् संयमेभ्यः भोगेभ्यः निर्विण्णः
यद्वा भोक्तृभोग्य भोग विभागातीतत्वं यच्चिन्तनं भवति संयमः तद्मे अत्यधिकं प्रीतम्। अहं हि तत्र विश्वात्मा विष्णुशक्तिः परावरा साक्षादेव समाराध्या देवो वा पुरुषोत्तमः। तो अहम विष्णुशक्तिः परा अवरा च विश्वात्मा विष्णुशक्तिः साक्षादेव समाराध्या क्व संयमेन इति ते कथिता देवो वा पुरुषोत्तमः। तत्र यतो हि आवयोरविनाभाव संबंधः अनपायिनी, तो अनपायिनीं शक्तिं वा आराधयेत्, शक्तिमान वा आराध्यते, शक्तिमतः वा आराधनां कुर्यात्। साक्षादेव समाराध्या देवो वा पुरुषोत्तमः। साक्षात् विष्णुशक्तिं शक्तिर्वा समाराध्या पुरुषोत्तमः देवः वा समाराध्या इति ते कथिता सम्यक् उपायास्त्रय ऊर्जिताः। शृणोपायं चतुर्थं वै सर्वत्याग समाह्वयम्। सर्वधर्मान् परित्यज्य सर्वान् उच्चावचाङ्गकान् संसारानल संतप्तो मामेकां शरणं व्रजेत। अहं हि शरणं प्राप्ता नरेण अनन्यचेतसा प्रापयाम्यात्मनात्मानं निर्धृत्वा खिलकल्मषम्। तो संयमं यत् प्रोक्तं चतुर्था उपाय, अत्र चतुर्थः उपाय यत् प्रोक्तं तद्भवति सर्वत्याग समाह्वयम् अर्थात संन्यासः। जी आदौ विहितानां कर्मणाम् अनुष्ठानं, द्वितीयः सांख्य योगः, तृतीयः सांख्यः, चतुर्थः संन्यासः। चतुर्थः इदानीं वक्ष्यते। तो चतुर्थं संक्षेपेण अत्र सूच्यते चतुर्थः उपायः और अग्रिमे अध्याये दशमे अध्याये अस्य विस्तरः भविष्यति। धर्मान् परित्यज्य सर्वान् उच्चावचाङ्गतान्, उच्चा लोकधर्माः देशधर्माः भवन्ति, वैदिकधर्म शास्त्रोक्ता धर्माः सर्वविधान् धर्मान् परित्यज्य। यदानीं सर्वधर्मान् परित्यज्य उच्च अवच अंगकान्, उच्च धर्मस्य उच्च अंगानि भवन्ति धृति क्षमा दमो स्तेयम् इत्यादिवत्। अवचाः अंगानि भवन्ति एषः पुंसां परो धर्म यद्योगेन आत्मदर्शन यज्ञादिरेव धर्मः। तत् धर्मान् सर्वविधान् धर्मान् लौकिकान् वैदिकान् परित्यज्य यदानीं संसारानल संतप्तः, संसारेण यदानीं निर्वेदः जायते, संसार रूपी अनलेन यदानीं संतप्तः भवति तदानीं मामेकां शरणं व्रजेत्। अनन्यः न अन्य इति अरणः। मद्व्यतिरिक्तस्य कस्यापि शरणागतः मा भूत्। अहं हि शरणं प्राप्ता नरेण अनन्यचेतसा प्रापयाम्यात्मनात्मानं निर्धूता अखिल किलमिष। एवं अनन्यचेतसा अहम शरणं प्राप्ता अहम आत्मना आत्मानं प्रापयामि, स्वयं स्वात्मानं प्रापयामि। तत् कथं प्रापयामि? न्यास विद्यायां यदा प्रोक्तं वसुरण्वो विहूरसि प्राणे त्वमसि संधाता ब्रह्मन् त्वमसि विश्वसृक्। अग्नेर्वर्चोदा त्वमसि द्युम्नोदा त्वमसि चंद्रमसा ओजोदा त्वमसि किं सूर्य द्युम्नोदा त्वमसि चंद्रमसा उपयाम गृहीतोऽसि। स्वामिन् स्वशेषं स्ववशं स्वभरत्वेन निर्भरं स्वदत्त स्वधियं स्वार्थं स्वस्मिन् न्यस्यति माम स्वयं। ये न्यास विद्या वर्तते रामसलाई महाभागा। ये वैष्णव मते अस्य बहु प्रचारः वर्तते, श्री वैष्णवानां मते। तो तत् अहं हि शरणं प्राप्ता नरेण अन्येन चेतसा, ये अन्यन्य चेतसा मम शरणागतः तम आत्मनात्मानं तम निर्धूत अखिल किलमिषं निष्पापं निष्कलंकं जनं स्वयं आत्मना आत्मानं प्रापयामि। तो स्वस्मिन् स्वदत्त स्वधियं स्वार्थं स्वस्मिन् न्यस्यति माम स्वयं इति भगवत्या अत्र ये निष्पापाः और किं सन्ति अनन्य चेतसा ये भगवत्याः शरणं प्राप्ताः तामहं स्वयं आत्मना आत्मानं प्रापयामि इति भगवत्या आश्वस्ता। ते सन्ति
चतुर्थ उपायं समाश्रित्य ये सन्यासिनः भवन्ति। आत्मैत्युपगच्छन्ति ग्राहयन्ति च इति श्री प्रपञ्चसारे प्रपञ्च पञ्चरात्रसारे लक्ष्मीतन्त्रे उपायप्रकारविवरणं नाम षोडशोऽध्यायः। ओम नारायणः परो व्यक्ता दण्डमव्यक्तसम्भवं मण्डस्यान्तस्तु मे लोका सप्तदीपा च मेदिनी। नारायण नमो नारायण। दिवाकर महाभागा परश्वः सूर्य